नमः सर्वेभ्यः। अस्माकं समासवाक्ये भवतां सर्वेषां स्वागतम्। अस्माकं विषयः अस्ति उपपदसमासः इति। तत्र उपपदसमासस्य विधायकं सूत्रमस्ति उपपदम् अतिङ् इति सूत्रं। सूत्रार्थः अस्ति संज्ञकं यदि सुबन्तं समर्थेन कृदन्तेन प्रातिपदिकेन सह नित्यं समासः भवति। उपपदसंज्ञकस्य सुबन्तस्य समर्थेन कृदन्तेन प्रातिपदिकेन नित्यं समासः तत्पुरुषसमासः। तर्हि अतिङ् इति अत्र उक्तं। तत्र किमर्थम् अतिङ् इति ग्रहणम् इत्येव महती चर्चा जायते। सामान्यतया सः सुपा इति सूत्रस्य अधिकारः भवति। सः सुपा इत्यनेन सः सुपा इत्यस्य सुप्सुपा इति सुप्सुपसमासः इति वदन्ति। सुबन्तं सुबन्तेन समस्यते इत्यस्य अधिकारः समासप्रकरणे सर्वत्र भवति। अतः अत्रापि भवेत् सुबन्तं सुबन्तेन समस्यते इति अत्रापि अधिकारः भवति। तर्हि किमर्थम् अतिङ् इति ग्रहणं कृतमस्ति? सुबन्तं तिङन्तेन समस्यते इति नास्ति खलु। तर्हि किमर्थम् अतिङ् इति ग्रहणम् अस्मिन् सूत्रे कृतमस्ति इति एव विषयः इति एव चर्चा जायमाना अस्ति। तर्हि उपपदम् अतिङ् इति सूत्रे अतिङ् इति पदस्य का आवश्यकता इति विषयः अस्ति। सामान्यतः सुप्सुपा इत्यस्य अधिकारः सुबन्तं सुबन्तेन समस्यते इति जानीमः। तर्हि स्वतः एव सुबन्तस्य तिङन्तेन समासस्य प्राप्तिः एव नास्ति। तर्हि किमर्थं अतिङ्ग्रहणम् इति विषयः अस्ति। तत्र एकः प्रश्नः भवति। यदि वयं वदामः तुमुन्नूलौ क्रियायां क्रियार्तायाम् इत्यत्र क्रियायां क्रियार्तायाम् इत्यत्र या सप्तमी वर्तते उपपदसप्तमी वर्तते। तत्र उपपदं सप्तमी स्तम् इत्यनेन उपपदसप्तमी वर्तते। क्रियार्ता क्रिया वर्तते चेत् एव धातुतः तुमुन्नूलौ प्रत्ययो भवतः इदानीं पठितुं गच्छति इति वदामः चेत् गमनक्रिया क्रिया किमर्थं वर्तते इति चेत् गमनक्रिया क्रियार्थं वर्तते। तर्हि गमनक्रिया क्रियार्था क्रिया किमर्थम् इत्युक्ते तस्य उद्देश्यम् अन्यस्याः क्रियायाः साधनम् एव। तर्हि इदानीम् अत्र एकम् उदाहरणमस्ति। कारकः व्रजति। कारकः इत्यत्र नुवुल् प्रत्ययः वर्तते। तर्हि कर्तुं व्रजति इति टुमुल् प्रत्ययः। अथवा हारकः व्रजति हर्तुं व्रजति इति उदाहरणद्वयम्। तर्हि अस्मिन् उपपदम् अतिङ् इति सूत्रे सुबन्तं सुबन्तेन समस्यते। अतः कारकः व्रजति इत्यत्र कारकव्रजति इति समासः न सिद्ध्यति। एवं कर्तुं व्रजति इत्यपि समासः न सिद्ध्यति। हारकव्रजति इत्यपि न सिद्ध्यति। यतोहि सुबन्तं सुबन्तेन समस्यते। अत्र तिङन्तपदं वर्तते व्रजति इति। अतः अत्र समासः तत्र यतोहि तत्र तिङन्तपदम् अत्र उपपदमस्ति। यदि वयं चिन्तयामः अत्र व्रजति इति पूर्वपदं वर्तते, व्रजति इति उपपदं वर्तते। अत्र व्रजति इति उपपदे सति एव कृ धातुतः नूल् प्रत्ययः विद्यते। कारक इति शब्दः लभ्यते। तर्हि व्रजति इति तिङन्त उपपदस्य उपपदं वर्तते। तर्हि कारक इति शब्देन सह समासः भवति वा इति चेत् अत्र वस्तुतः समासः प्राप्तः। अतः तस्य निषेधाय अतिङ्ग्रहणं कृतमिति मन्तुं न शक्यते। यतोहि सुप्सुपा इत्यस्य अधिकारात् सर्वत्र सुबन्तं सुबन्तेन एव समस्यते। अतः व्रजति कारकः इत्यत्र समासः प्राप्तः एव नास्ति। यतोहि व्रजति इति तिङन्तपदम् अस्ति। अतः तस्य वारणाय अतिङ् इति पदं स्यात् इति न वक्तुं शक्यते। ओके। तर्हि अत्र तुमुन्नूलो क्रियायां क्रियार्थायाम् इत्यनेन यः समासः लभ्यते इत्युक्ते यत्र किं नूल् प्रत्यान्तशब्दः अपि च तुमुल् प्रत्यान्तशब्दः यस्य तिङन्तेन सह समासस्य प्राप्तिः सम्भाव्यते इति कृत्वा अत्र अतिङ्ग्रहणं कृतं वा इति चेत् तथा वक्तुं न शक्यते। यतोहि
सुप्सुपा एव समासः सर्वत्र अस्ति, अत्रापि सुप्सुपा एव समासः स्यात्, अतः अत्र समासः एव अप्राप्तः। तदनन्तरम् अन्यत् उदाहरणमपि अस्माभिः दृष्टं, तत्र माङ्गिलुङ् इति सूत्रेण माङ्गि इति सप्तमी निर्देशात् माङ् इति उपपदस्य मा भावान् भूत् इत्यत्र भूत् इत्यत्र लुङ्लकारस्य प्रयोगः अस्ति। वस्तुतः अभूत् इति स्यात्, परन्तु मा शब्दस्य योगे न माङ् योगे इत्यनेन अत्र अडागमस्य निषेधः भवति। अतः मा भावान् भूत् इति एकं लौकिकव्यवहारः अस्ति, मा भावान् भूत् इति। इदानीं मा भावान् भूत् इत्यत्र मा इति शब्दस्य, यतोहि अत्र माङ्गी इति पदम् उपपदरूपेण अस्माभिः स्वीक्रियते, यतोहि माङ्गी इति सूत्रे माङ्गी लुङ् इति सूत्रे माङ्गी इति सप्तम्यन्तमस्ति। सप्तमी निर्देशात् तत्रोपदं सप्तमीस्थम् इत्यनेन तत्र माङ्गी इति पदस्य उपपदसंज्ञा जायते इति मन्यते चेत्, तर्हि उपपदसंज्ञकस्य सुबन्तस्य माङ् इति सुबन्तस्य अभूत् इति तिङन्तेन समासः सिद्ध्यति, तस्य निवारणार्थम् अतिङ्ग्रहणं कृतम् इति वक्तुं शक्यते वा इति चेत्, तत्र पुनः यथा पूर्वम् उक्तम्, अत्र सुप्सुपा इति अधिकारः वर्तते। अतः सुप्सुपा इति अधिकारवशात् अत्र तु समासः प्राप्तः एव नास्ति। सुबन्तस्य माङ् इति सुबन्तस्य भूत् इति तिङन्तेन सह समासः प्राप्तः एव नास्ति, यस्य निषेधार्थम् अतिङ्ग्रहणं कृतम्। अतः उभयत्रापि अतिङ्ग्रहणस्य सार्थकता न लभ्यते एतादृश उदाहरणेषु। तर्हि किमर्थम् अतिङ्ग्रहणं कृतम् इति अस्माभिः द्रष्टव्यम्। अत्र नागेशः किं वदति इति चेत् माङ्गी इति सूत्रे माङ्गी इति पदं वस्तुतः उपपदसप्तमी एव नास्ति, अतः उपपदसंज्ञकस्य सुबन्तेन समासः तिङन्तेन समासः इति एतादृशचर्चायाः अवसरः एव नास्ति। अत्र उपपदसमासस्य प्राप्तिः एव नास्ति। अत्र उपपदसंज्ञकम् अस्ति चेदेव उपपदसमासः। अतः मा भवान् भूत् इत्यत्र तु मा इत्यस्य उपपदसंज्ञा एव नास्ति इति सः वदति माङ्गी लुङ् इत्यत्र। वस्तुतः माङ्गी इति तु तत्र विषयसप्तमी अथवा सती सप्तमी इति वक्तुं शक्यते। इत्युक्ते माङ् इति वर्तते चेत् धातुतः किं लुङ्लकारः भवति एवम् अर्थः भवितुमर्हति। तत्र उपपदसंज्ञा नास्ति इति सः वदति। अतः अत्र अतिङ्ग्रहणस्य आवश्यकता नास्ति, व्यर्थमेव इति प्रतीयते इति वदति। तर्हि अन्ततो गत्वा अस्य समाधानं किम् इति चेत्, महाभाष्ये भाष्यकारः पतञ्जलि अस्य समाधानं व्यापकसिद्धान्तेन करोति इति। ततः आरभ्य वयं पश्यामः तत्र किं विजयलक्ष्मी भगिनी पठति वा? परिच्छेदद्वयं पठतु। भगिनी, महाभाष्ये ततः वा? आम्। महाभाष्ये भाष्यकारः पतञ्जलिः अस्य समाधानं ज्ञापकसिद्धान्तेन करोति। तर्हि सिद्धे सति यत् अतिङ् इति प्रतिषेधं शास्ति तज् ज्ञापयति आचार्यः अनयोः योगयोः निवृत्तं सुप्सुपेति। न अवगच्छामि भगिनी। तथैव अग्रिमपरिच्छेदमपि पठतु। वस्तुतस्तु अर्थः एवं यत् यदा अस्मिन् सूत्रे सः सुपा इति सूत्रात् सुपा इत्यस्य अनुवृत्तिः आगच्छति, तदा सुबन्तस्य समासः सुबन्तेनैव सह भविष्यति, तिङन्तेन सह तु भवितुं नार्हति। तर्हि अतिङ् इति ग्रहणं व्यर्थमेव अभवत् खलु। व्याकरणशास्त्रे पाणिनेः किमपि वचनं निष्प्रयोजनं न भवति। अतः अतिङ् इति पदं व्यर्थं तत् इदं ज्ञापयति यत् अस्मिन् सूत्रे
तथा पूर्वसूत्रे कुगतिप्रादयः इत्यत्र च सुपा इति पदस्य अनुवृत्तिः न आयाति। उपपदम् अतिङ् इति सूत्रे यद्यपि सुपा इति पदस्य अनुवृत्त्या तिङन्तेन सह समासः निषिद्धः भवति, तथापि अतिङ् इति शब्दस्य ग्रहणेन विशेषसूचनायाः ज्ञापनं भवति। सा सूचना का इति चेत् सुपा इति पदस्य अस्मिन् सूत्रे अनुवृत्तिः न भवति इति। यदा सुपा इत्यस्य अनुवृत्तिः न आयाति तदा उपपदस्य समासः सुबन्तेन अभूत्वा असुबन्तेन इत्युक्ते कृदन्तेन साकं भवति। अतिङ् इति पदे नै तत्पुरुषसमासः वर्तते। नयः अर्थः पर्युदासः। पर्युदासः सदृशस्य ग्रहणं करोति, अतः अतिङ् इति पदस्य अर्थः भवति तिङन्तात् भिन्नः किन्तु तिङन्तसदृशः इति। तिङन्तभिन्नः तिङन्तसदृशः तु कृदन्तशब्दः एव भवति, यतोहि तिङ् प्रत्ययः अपि धातुतः विहितः अस्ति, कृत् प्रत्ययः अपि तथैव भवति। अतः अतिङ् इति शब्दस्य तात्पर्यं यत् अत्र यः समासः भवति सः समासः सुबन्तेन न भवति, अपि तु तिङन्तभिन्नेन तिङन्तसदृशेन सह भवति। इदमेव अतिङ् ग्रहणस्य प्रयोजनं। तर्हि सिद्धे सति यत् अतिङ् इति प्रतिषेधं शास्ति तत् ज्ञापयति आचार्यः अनयोः योगयोः निवृत्तं सुप्सुपेति इति उपपदम् अतिङ् सूत्रस्य महाभाष्यम्। अत्र पूर्वमेव वयं जानीमः सः सुपा इति सूत्रेण यत् सुबन्तेन सह सुबन्तस्य एव समासः भवति इति। अतः उपपदम् अतिङ् इति सूत्रे अतिङ् इति शब्दस्य पदस्य प्रयोजनम् एव नास्ति इति, व्यर्थं भवति इति अर्थः निष्पद्यते। परन्तु व्याकरणशास्त्रे तु पाणिनेः वचनं कदापि निष्प्रयोजकः न भवितुम् अर्हति। अतः अतिङ् इति पदं व्यर्थं न भवितुम् अर्हति। अपि च कुगतिप्रादयः इत्यत्र च इति समुच्चयार्थे च इत्यस्य ग्रहणम् अपि व्यर्थं न भवितुम् अर्हति। तस्य समाधानं पतञ्जलि महर्षिणा कथं दीयते इति अत्र दत्तमस्ति, तदहं किञ्चित् एव अवगच्छामि। अत्र अतिङ् इति शब्दः तु नै तत्पुरुषसमासेन निष्पद्यते। अत्र पर्युदासार्थे नै इत्यस्य प्रयोगः अस्ति। पर्युदासः इत्युक्ते अतिङ् इति वदने तिङन्तात् भिन्नः परन्तु तिङन्तसदृशः इति। तिङन्तात् भिन्नः बहु किमपि भवितुम् अर्हति, परन्तु तिङन्तात् भिन्नः तिङन्तसदृशः इति यदा वदामः तदा केवलं मनसि कृदन्तः इत्येव आयाति। यतोहि तिङन्त अपि च कृदन्तद्वयोः धातुद्वयोः प्रत्यययोः धातुतः एव विहितः भवतः। अतः अतिङ् इति यदा अतिङ् इति वदने इति सम्यक् वा भगिनि? अतिङ् इति यदा वदने तिङन्त भिन्नः
अपि च तिङन्तसदृशः किमपि आनयतु इति वदति। तत् केवलं कृदन्तः एव भवितुम् अर्हति। अतः अत्र तिङ् इति शब्दस्य निष्प्रयोजनं कदापि न भवितुमर्हति। तस्य विषये महाभाष्ये पतञ्जलि महर्षि वदति अतिङ्ग्रहणस्य प्रयोजनं तर्हि सिद्धे सति यत् अतिङ् इति प्रतिषेधं शास्ति। इत्युक्ते अत्र तु अतिङ् इत्यस्य इति पूर्वमेव वयं जानीमः समासः कदापि तिङन्तेन सह न भवति। अतः सिद्धे सति यद् अतिङ् इति प्रतिषेधं शास्ति तद् किं ज्ञापयति इत्युक्ते तद् ज्ञापयति आचार्यः अनयोः योगयोः निवृत्तं सुप्सुपे इति। तद् न अवगच्छामि। निवृत्तम् इत्युक्ते नयोः योगयोः इत्युक्ते उपपदम् अतिङ् इति सूत्रे अनन्तरं कुगति प्रादयः इत्यत्र उभयत्र अनयोः योगः इत्युक्ते सूत्रम् अनयोः योगयोः सुप्सुप इति अधिकारः निवृत्तः। निवृत्तः इत्युक्ते तदपि आयाति। अनुवृत्तिः न भवति अनुवृत्तिः न भवति अनुवृत्तिः न आयाति। अतः सूत्रे एव किञ्चित् विवरणं दीयते पाणिनिना। एवं वा? आमाम् इत्युक्ते एता सम्यक्तया उक्तवती। इत्युक्ते सुप्सुपा इति अधिकारः सर्वत्र वर्तते तर्हि सुबन्तं सुबन्तेन समस्यते इति वयं जानीमः। अतः तिङन्तेन न समस्यते एव। अतः किमर्थम् अतिङ् इति वक्तव्यं तदर्थम् अतिङ् इति वक्तव्यम् इति नास्ति। तर्हि व्यर्थं खलु अतिङ् इति पदं व्यर्थं खलु इति चेत् व्यर्थं भूय अस्मान् ज्ञापयति यत् अत्र वस्तुतः सुप्सुपा इत्यस्य अधिकारः नास्ति। अत्र अस्मिन् सूत्रे उपपदम् अतिङ् इति सूत्रे अनन्तरं कुगति प्रादायः इति सूत्रे अपि सुप्सुपा इत्यस्य अधिकारस्य निवृत्तिः भवति। तदेव तत्र ज्ञापनम्। अतिङ् इति प्रतिषेधेन एतादृश शासनं करोति यत् निर्देशं करोति यत् अत्र सुप्सुपा इत्यस्य अधिकारः नास्ति। सामान्यतया व्याकरणशास्त्रे तत्र किञ्चित् पदं वर्तते चेत् तत्र तस्य कश्चन अर्थः अवश्यं भवति। एवम् अत्र अतिङ् इति पदस्य कश्चन विशेषः अर्थः अस्ति सामान्य अर्थः नास्ति। अत्र विशेषसूचनायाः ज्ञापनं भवति। तादृशसूचना का इति चेत् अतिङ्ग्रहणेन सुप्सुपा इति अधिकारस्य निवृत्तिः भवति इति अर्थः। तर्हि अतिङ् इति पदस्य कः अर्थः इति चेत् अतिङ् इत्यत्र नैतत्पुरुषसमासः पर्युदासः प्रसजप्रतिषेधः नास्ति पर्युदासः तिङन्तात् भिन्नः तिङन्तसदृशः। तर्हि धातुतः प्रत्ययद्वयमेव विहितं भवति। एकः प्रत्ययः तिङ् प्रत्ययः अन्यः अस्ति कृत् प्रत्ययः धातुतः विद्यमानः प्रत्ययः। तर्हि तिङ् भिन्नः चेत् कृत् प्रत्ययः एव भवेत्। तर्हि अतिङ् ग्रहणेन तत्र कृदन्तशब्दः भवेत् इति अर्थः आयाति। अत्र यः समासः जायते अतिङ् इति शब्दस्य ग्रहणेन तात्पर्यं किम् इति चेत् अत्र यः समासः जायते सुबन्तं कृदन्तप्रातिपदिकेन समासः भवति इति अर्थः आयाति। तत्र पूर्वपदं सुबन्तं कथं भवति सुप्सुप इति निवृत्ति अधिकारस्य निवृत्तिः अस्ति खलु। तर्हि कथं पूर्वपदं सुबन्तम् इति वदति। पूर्वपदमपि कृदन्तं प्रातिपदिकं भवेत् उत्तरपदमपि कृदन्तप्रातिपदिकं भवेत् इति वदामः चेत् तदानीं तत्र वयम् अवगच्छामः पूर्वपदं तु उपपदं भवेत् खलु। उपपदं भवेत् पूर्वपदं। तर्हि तत्र पदं भवेत् पूर्वपदं तु पदं भवेत् उपपदं पदं भवेत्। तर्हि पूर्वपदं सुबन्तं भवेत् उत्तरपदं कृदन्तप्रातिपदिकं भवेत् इति एवम् अर्थः आयाति। अत्र अतिङ्ग्रहणेन सुप्सुपा इति अधिकारस्य निवृत्तिः भवति परन्तु तथापि पूर्वपदम् उपपदमेव भवेत्। तत्र उपपदं तु सुबन्तं भवति। तर्हि अत्र किमर्थं तिङन्तं न भवति इति चेत् अत्र अतिङ् इति उक्तं खलु। तर्हि उपपदम् अतिङ् भवेत्। उपपदम् अतिङ् इति पदस्य अन्वयः पूर्वपदेन अपि भवति उत्तरपदेन अपि भवति। तत्र किमर्थम् इति अग्रे उच्यते।
परन्तु अतिङ् इति यः शब्दः वर्तते तस्य अन्वयः पूर्वपदेनापि भवति उत्तरपदेनापि भवति। पूर्वपदम् उपपदम् इति यद् उक्तम् अतिङ् इति उक्तत्वात् तत्र सुबन्तमेव भवेत्। उत्तरपदम् अतिङ् इति उक्तत्वात् तत्र उत्तरपदं कृदन्तप्रातिपदिकं भवेत्। यदि उत्तरपदमपि सुबन्तमेव इति वदति तर्हि सुप् इति अधिकारस्य निवृत्तिः इति कथं वक्तुं शक्यते? विशेषसूचना इति उक्तं तर्हि पूर्वपदं सुबन्तम् इति निर्णयः कृतः, यतोहि पूर्वपदम् अतिङ् इति ग्रहणेन पूर्वपदम् उपपदं भवेत्, अतिङ् भवेत्। अतः तुमुन्नूलौ क्रियार्तायाम् इत्यत्र व्रजति कारकः इत्यत्र समासः न जायते। यद्यपि पूर्वपदम् उपपदम् अस्ति, व्रजति इति उपपदम् अस्ति, परन्तु सुबन्तं नास्ति इति कृत्वा व्रजति कारकः इत्यत्र समासः न जायते। तर्हि पूर्वपदम् उपपदं भवेत्, सुबन्तमपि भवेत्। अतिङ्ग्रहणेन सुबन्तम् इति अर्थः आयाति। तर्हि उत्तरपदमपि सुबन्तमेव भवेत् वा इति चेत् उत्तरपदमपि सुबन्तं भवति चेत् सुप् इत्यस्य अधिकारः निवृत्तः इति कथं वक्तुं शक्यते? अतः उत्तरपदे एव तत्र विशेषः वर्तते। तर्हि उत्तरपदे अतिङ् इत्यनेन तिङ् भिन्नः इति अर्थः, तिङ् भिन्नः इति अर्थः, तर्हि कृदन्तः इति अर्थः आयाति। पूर्वपदे यद् अतिङ् इति अस्ति तत्र तु तिङ् नास्ति इति प्रसज्यप्रतिषेधः इति अर्थः अस्माभिः स्वीकर्तव्यः। उपपदं यत् अतिङ् अस्ति इत्युक्ते तिङ् नास्ति तर्हि सुप् एव भवेत्। तिङ् नास्ति यतोहि पदं तु द्विविधं, सुबन्तं तिङन्तं। तिङन्तं नास्ति चेत् सुबन्तमेव भवेत्, अतः पूर्वपदं सुबन्तमेव। तर्हि उत्तरपदं किं भवेत् इति चेत् अतिङ् इति ग्रहणेन तत्र नै तत्पुरुषसमासः पर्युदासः तिङ् भिन्नः तिङ् सदृशः तर्हि कृदन्तः इति अर्थः आयाति। तर्हि सिद्धे सति पूर्वमेव सिद्धं सुप् इति अधिकारेण, अतः अतिङ्ग्रहणं वस्तुतः व्यर्थं सत् अस्मान् ज्ञापयति यत् अत्र सूत्रद्वये कुगतिप्रादयः उपपदम् अतिङ् इति सूत्रद्वये सुप् इत्यस्य अधिकारः निवृत्तः वर्तते इति भाष्यकारस्य अभिप्रायः। अवगतं वा? नमस्कारः भगिनि। नमस्कारः, श्रूयते वा? आमां वदतु भगिनी। परन्तु भूगतिप्रादयः इत्यस्मिन् सूत्रे सुप् इति अधिकारः अस्ति इति अस्माभिः पठितं किल? न, तत्र तु सुप् इत्यस्य तत्रापि तस्मिन् सूत्रे वस्तुतः अतिङ् इति पदं नास्ति। भूगतिप्रादयः इति सूत्रे अतिङ् इति पदं नास्ति। तत्र सामान्य तत्रापि अस्माभिः दृष्टं सुप् इत्यस्य अधिकारः अस्ति इति वयं चिन्तयामः, परन्तु तत्र अपकर्षः अस्ति उपपदम् अतिङ् इत्यस्मात् अतिङ् इत्यस्य अपकर्षः अस्ति, येन सुप् इत्यस्य अधिकारः निवृत्तः भवति इति तत्रापि उक्तम्। एवं वा? अस्तु, पश्यामि। अतिङ् इति अनुक्त्वा कृत् इति एव वक्तुं शक्यते खलु भगिनि? अतिङ् इति पदस्य उभयत्र पूर्वपदे अपि अन्वयः उत्तरपदे अपि अन्वयः इति उक्तं मया खलु। कृत् इति वदति चेत् उपपदं कृत् भवेत् इति अर्थः आयाति। उपपदं कृत् भवेत् इति अर्थः आयाति, परन्तु तादृश अर्थः न विवक्षितः अस्ति। पूर्वपदं सुबन्तं भवेत् इति तावदेव। कृदन्तम् इत्युक्ते पूर्वपदमपि कृदन्तप्रातिपदिकम् इति अर्थः आयाति खलु। यदि भवती वदति उपपदं कृत् इति वदति चेत् तर्हि कृत् इत्यस्य अन्वयः कुत्र? अत्र प्रथमविभक्तौ अस्ति खलु कृत्। तर्हि पूर्वपदं कृत् इति भवति इति वदति वा? उपपदं कृत्, पूर्वपदं कृत्, तर्हि उत्तरपदं किं भवेत्? उत्तरपदं सप्तमी इति तत्र न कार्यं करोति वा? अत्रोपदं सप्तमीस्थम् इति कार्यं करोति। तर्हि भवती वदति कृत् इति पदम् उत्तरपदे अन्वयः, पूर्वपदं तु सुबन्तम् उपपदम् इति वदति वा? परन्तु पूर्वपदम् उपपदं सुबन्तम् इति अर्थः कथम् आयाति? सुप् इति अधिकारः निवृत्तः खलु। तर्हि इदानीं कृत् इति पदस्य अन्वयः पूर्वपदेनापि भवेत् उत्तरपदेनापि भवेत्। सुप् इत्यस्य अधिकारः निवृत्तः इति वदामः। तर्हि पूर्वपदम् उपपदं कृत् इति यदि वदति निवृत्तः मास्तु। किं निवृत्तः मास्तु? सुप् इत्यस्य अनुवृत्तिः। तर्हि कृत् इत्यनेन सह अन्वयं कृत्वा वदतु।
तत्र पूर्वपदं सुप् इति सुप् सुपा इति सूत्रेण वक्तुं न शक्यते वा यथा न उपपदं पतिङ् इत्यत्र पूर्वपदं सुप् इत्यत्र क्लेशः न भवति उत्तरपदं कृदन्तं भवति खलु कृदन्तं सुपा इति भवति तदा तत्र क्लेशः अस्ति खलु कृदन्तं सुपा न भवति कृदन्तं तु प्रातिपदिकमेव भवति कृत् प्रत्ययः यस्य अन्ते वर्तते तद् कृदन्तं तत् प्रातिपदिकं भवति अतः कृदन्तं सुबन्तम् इति वदति चेत् क्लेशः अस्ति कृदन्तं सुबन्तं कदापि न भवति सुप्सुपा इति अधिकारः निवृत्तः नास्ति चेत् उत्तरपदं सुपा इति भवति तत्रैव कृत् इत्यस्यापि अन्वयः अस्ति इति वदति चेत् कृता सुपा इति वदति चेत् तत्र क्लेशः अस्ति सुपा कृता न भवति कदापि सुप् न भवति परन्तु कृत् तु प्रत्यययोजनेन सुप् भवितुम् अर्हति न कृत् सुप् न भवति भगिनि कृत् प्रत्यान्तशब्दात् सुप्रत्ययस्य विधानेन तदानीं सुबन्तं भवति तदानीं सुबन्तमेव इति वदामः कृदन्तम् इति न वदामः अस्तु अस्तु कृदन्तम् इत्यस्य अर्थः कृत् अन्ते यस्य सः कृत् अन्ते यस्य सः कृदन्तः शब्दः तर्हि इदानीम् अहं वदामि गत इत्यत्र कृत् प्रत्ययः अन्ते वर्तते इति कृत्वा गत इति प्रातिपदिकम् इदानीं सुप्रत्ययं योजयामः चेत् तत् सुबन्तं भवति सुप् अन्ते यस्य सः कृदन्तं इति भिन्नं सुबन्तमिति भिन्नम् अस्तु भगिनि ओके तर्हि अग्रे गच्छामः लक्ष्मी भगिनी पठितुम् इच्छति वा क्षम्यताम् आं भगिनि आं महोदय कृदतिङ् इत्यत्र तृतीयविभक्तिवचनं नास्ति खलु कृदतिङ् इत्यत्र क्षम्यताम् इदानीं सूत्रं किम् अयो कुगदिप्रदेशः उपपदमतिङ् इत्यत्र द्वयमपि प्रथमविभक्त्यामेव अस्ति तर्हि तृतीया कृतासः समासः इति कथं तत्र अवगमनं भवति तत्र अतिङ् इति पदं प्रथमविभक्तौ अस्ति खलु तस्य किमर्थं द्विवारम् आवृत्तिः इति अग्रे उच्यते महोदय अस्तु अस्तु तत्र गत्वा पश्यामः तदानीं पृच्छतु न अवगम्यते चेत् किञ्चित् अग्रे गच्छामः तत्र लक्ष्मी भगिनी पठामि भगिनि अत्र भाष्यकारः पतञ्जलिः कथयति यत् उपपदम् अतिङ् इति सूत्रे अतिङ् इति पदं वस्तुतः व्यर्थं सत् ज्ञापकं भवति यतोहि सः सुपा इत्यतः सुप्सपा इति पदद्वयस्य अनुवृत्तिः यदि अत्रापि अभविष्यत् तर्हि पूर्वसिद्धत्वात् एव तिङन्तेन सह समासस्य प्रसक्तिः एव नास्ति येन अतिङ् इति प्रतिषेधः निरर्थकः अभविष्यत् अतः आचार्यः पाणिनिः अतिङ् इति निषेधं कृत्वा अस्मान् ज्ञापयति यत् अत्र कुगदिप्रादयः तथा उपपदमतिङ् इति सूत्रद्वये सुप् सुपा इत्यस्य अनुवृत्तिः निवृत्ता समाप्ता अभवत् अनुवृत्तेः निवृत्त्या सुबन्धस्य तिङन्तेनापि सह समासस्य या प्रसक्तिः प्राप्ता आसीत् ताम् अनिष्टां प्रसक्तिं निवारयितुम् एव आचार्येण पृथक् निषेधः कृतः एतेन ज्ञापकेन एतत् सिद्धं भवति यत् उपपदसमासे सुप् सुपा अर्थात् सुबन्धस्य सुबन्धेनैव समासः भवेत् इति नियमस्य बाध्यता नास्ति तेनैव कारणेन गतिकारकोपपदानां कृतन्तैः सह सुप्रत्ययोत्पत्तेः पूर्वमेव समासः
इति शास्त्रसिद्धः नियमः सिद्धो भवति। एकैकं वाक्यं स्वीकृत्य वदिष्यामि, किञ्चित् क्लेशः अस्ति अवगमने। अत्र भाष्यकारः पतञ्जलिः कथयति यत् उपपदम् अतिङ् इति सूत्रे अतिङ् इति पदं व्यर्थं सत् ज्ञापकं भवति। यतोहि अत्र सहसुपा इति इत्यतः सुप्सुपा इति पदद्वयस्य अनुवृत्तिः यदि अत्रापि अभविष्यत्, इत्युक्ते उपपदम् अतिङ् इत्यत्रापि सहसुपा इत्यस्य अनुवृत्तिः भवति चेत् पूर्वसिद्धत्वात् एव तिङन्तेन सह समासस्य प्रसक्तिः एव नास्ति। पूर्वसिद्धत्वादेव तिङन्तेन सह समासस्य प्रसक्तिः एव नास्ति। तस्य अर्थः न अवगतवती भगिनी। पूर्वसिद्धत्वादेव तिङन्तेन सह समासस्य प्रसक्तिः एव न, इत्युक्ते सुबन्धेन सह सुबन्धेन सह युज्यते, तत्रैव समासः भवति इति सामान्यनियमः अस्ति। तदेव अधिकारसूत्रः अपि। तर्हि अत्र अतिङ् इति यत्र अस्ति उपपदम् अतिङ् इति सूत्रे सुप्सुपा इत्यस्य अनुवृत्तिः अत्रापि भवति चेत् तदैव अर्थः स्यात्, किन्तु अत्र अतिङ् इति प्रतिषेधः तर्हि निरर्थकं भवति। अतिङ् इत्यस्यापि तिङ् नास्ति, सुप् अस्ति इति स्वीकुर्मः चेत् तर्हि अस्य आवश्यकता नास्ति। सः सुप इत्यनेन एव तादृश अर्थः लभ्यते खलु। तर्हि अतिङ् इति पृथक्तया वक्तव्यस्य आवश्यकता नास्ति। अतः आचार्यपाणिनिः अतिङ् इति निषेधं कृत्वा अस्मान् ज्ञापयति। अतिङ् इति निषेधार्थे निषेधं कृत्वा अस्मान् ज्ञापयति यत् अत्र कुगतिप्रादयः उपपदमतिङ् इति सूत्रद्वये सुप्सुपा इत्यस्य अनुवृत्तिः निवृत्ता समाप्ता अभवत्। अतः एव अत्र अतिङ् इति निर्दिष्टार्थं पाणिनिमहर्षिः अस्मान् बोधयति यत् कुगतिप्रादयः उपपदमतिङ् इति सूत्रद्वये च सुप्सुपा इति अनुवृत्तिः मास्तु, तत्रैव समाप्ता भवति। अतिङ् इति एव स्वीकुर्मः। अत्र अतिङ् इत्यस्य तिङ् नास्ति, सुप् इति अर्थः नास्ति, कृदन्तः इति अर्थः एव स्वीकुर्मः। अनुवृत्तेः निवृत्त्या भगिनी, अनुवृत्तिः प्रथमतया यदा निवृत्ता भवति तदानीं किं भवति इति चेत् तिङन्तेन सह अपि समासः भवितुम् अर्हति। इदानीम् उपपदम् इति सूत्रे अतिङ् इति पदम् एव नास्ति इति चिन्तयतु। सुप्सुपा इति अधिकारः अपि निवृत्तः इति चिन्तयतु। तदानीं किं भवति इति चेत् तिङन्तेन अपि समासः भवितुम् अर्हति तदानीं, यतोहि तत्र सुप्सुपा इति अधिकारः नास्ति, अतिङ् इति पदमपि नास्ति। तदानीं तिङन्तेन अपि समासः, तत्र नियमः एव नास्ति, यत्र कुत्रापि समासः भवितुम् अर्हति। सुप्सुपा इति तु अस्ति एव खलु, इदानीं नास्ति इति चिन्तयामः चेत् वा? उपपदम् इति सूत्रे यदि सुप्सुपा इत्यस्य अधिकारः निवृत्तः इति चिन्तयतु, तदानीं तत्र किं भवति इति चेत् तत्र तिङन्तेन समासः प्राप्यते। तदानीम् अतिङ् इति पदं तत्र स्थापनीयं। तर्हि अतिङ् इति पदस्य स्थापनेन किं भवति इति चेत् तिङन्तेन समासः न भवति इति अपि अर्थः आयाति, अपि च कृदन्तप्रातिपदिकेन समासः भवति इत्यपि अर्थः आयाति। इदानीं सुप्सुपा इत्यस्यापि अनुवृत्तिः नास्ति इति चिन्तयामः चेत् तर्हि अत्र तिङन्तेन सह सुबन्तः समस्यते इति अर्थः आयाति। तस्य अर्थः तादृश अनिष्टां निवारयितुं पृथक् निषेधः कृतः पाणिनिमहर्षिणा इति अत्र विशेषज्ञापकः अस्ति। एतेन ज्ञापकेन एतत् सिद्धं भवति यत् उपपदसमासे सुप्सुपा अर्थात् सुबन्धेन समासः एव भवति, सुबन्धेन एव समासः भवति इति नियमस्य बाध्यता नास्ति।
बाध्यता नास्ति इति किमर्थं वक्तव्यं भगिनि? अत्र सुप्सुपा इति अपि अधिकारः नास्ति इदानीम् उक्तम्। अतिङ् इत्यस्य तिङन्तम् इति अपि नास्ति इत्यर्थः आयाति। तर्हि अतिङ् इति पदं सूत्रे स्थापितं खलु प्राणिनेन, तेन वयम् अवगन्तुं शक्नुमः सुप्सुपा इति अधिकारस्य निवृत्तिः अस्ति, सुप्सुपा इति भवेत् इति नियमः नास्ति अत्र, नो चेत् अतिङ् इति पदस्य स्थापनं व्यर्थं भवति। अतः अत्र सुप्सुपा इति अधिकारः नास्ति। तर्हि तस्मात् एव तत्र परिभाषायाः ज्ञापकमपि भवति यत् गतिकारपूर्वपदानां कृदन्तैः सह सुपुत्पत्तेः पूर्वमेव समाप्तः इति परिभाषा अपि सिद्ध्यते। नियमस्य बाधकः इति किञ्चित् कन्फ्यूसिङ्ग् अस्ति भगिनि। आम्, तत्रैव नियमस्य बाध्यता नास्ति इति किमर्थं वक्तव्यम् इति सामान्यतया सुप्सुपा इति नियमः वर्तते खलु सर्वत्र। अत्र तु नियमस्य आवश्यकता नास्ति, तावदेव खलु। नियमस्य बाध्यता इत्युक्ते अपोसिङ्ग् द नियम इति किमपि नास्ति। बाध्यता मीन्स् अप्लिकबिलिटि आफ् द नियम। बाध्यता इत्यस्य बाधा इति न, नास्ति वा? बाधा इति बाध्यता। ओके, आम् आम् आम्। अत्र नियमस्य इति नियमनमपि नास्ति, रूल् इति अर्थः वा नियमस्य इत्यत्र? नियमनम् इति न, नियमः इत्युक्ते रूल्। ओ अस्तु अस्तु। तर्हि सुप्सुपा इति ओके नियमस्य अस्तु, इदानीं सम्यक्। अस्तु, सुप्सुपा इति विचारस्य इत्युक्ते तद् अधिकारस्य इम्प्लिमेण्टेशन् नास्ति इति खलु भगिनि? इत्युक्ते तत्र स्पष्टता नास्ति चेत् परिष्करोमि। इत्युक्ते वस्तुतः अत्र सुप्सुपा इति अधिकारः सर्वत्र भवेत् इति नियमः नास्ति, तावदेव। इत्युक्ते एतादृशप्रसङ्गः अपि भवितुमर्हति यत्र सुबन्तं कृदन्तेन समस्यते इति अपि भवति इति विशेषः वर्तते अत्र। सुप्सुपा इत्यस्य अधिकारः सर्वत्र अस्ति इति नास्ति। उपपदम् अतिङ् इत्यत्र तु अतिङ् इति पृथक् प्रतिषेधः पाणिनिमहर्षिः निर्दिष्टः, यतोहि अत्र सुबन्तः नास्ति, अपि च तिङपि नास्ति। अतिङ् इत्यनेन कृदन्तः एव निर्दिष्टः इति अर्थः अत्र। विशेषनिषेधः कृतः इति। सम्यक् वा भगिनि? आमाम् इति एव अस्ति। इत्युक्ते अतिङ्ग्रहणेन तत्र विशेषसूचना अस्माभिः। अत्र पर्युदासः प्रतिषेधः खलु भगिनि? पर्युदासः आमाम्, उत्तरपदेन पर्युदासः। अस्तु। भगिनी एकः प्रश्नः भगिनी। इति बैण्डिङ्ग् आब्लिगेशन् नास्ति इति, बाध्यता नास्ति इत्युक्ते सुप्सुपा एव समासः भवेत् इति आब्लिगेशन् नास्ति, इति कम्पल्शन् नास्ति। नियमस्य बाध्यता नास्ति इत्युक्ते कम्पल्शन् नास्ति इति, आवश्यकता नास्ति इति न, एतादृशनियमः सर्वत्र भवेत् इति नास्ति। न वदतु अरुण भगिनी। अत्र सहसुपा इति पदद्वयस्य अनुवृत्तिः यदि अत्रापि अभविष्यत् तर्हि पूर्वसिद्धत्वात् एव तिङन्तेन सह समासस्य प्रसक्तिः एव नास्ति। पूर्वसिद्धत्वं किमर्थम्? इत्युक्ते पूर्वसिद्धत्वम् इत्युक्ते सुप्सुपा इति अधिकारः सर्वत्र वर्तते, अतः सुबन्तं सुबन्तेन एव समस्यते इति पूर्वमेव सिद्धं। सर्वत्र समास अधिकारे सुप्सुपा इति अधिकारः वर्तते, अतः सुबन्तं सुबन्तेन एव समस्यते इति पूर्वमेव सिद्धम्। तर्हि पुनः किमर्थम् अतिङ् इति वक्तव्यम्? यत् तिङन्तं नास्ति तेन सह समस्यते इति किमर्थं वक्तव्यम्? अतिङ् इति वदनस्य आवश्यकता नास्ति, सुप्सुपा एव समस्यते इति वयं जानीमः।
तर्हि अत्र अतिङ् इति पदं किमर्थं स्थापितम् इति चेत् तत्र विशेषज्ञापनम् अस्ति। तादृशज्ञापनं किम् इति चेत् अत्र सुप्सुपा इति अधिकारः न भवति, सुप्सुपा इति अधिकारः न भवति। अपि च तत्र सुबन्तम् उपपदं कृदन्तप्रातिपदिकेन समस्यते इति अर्थः आयाति। इत्युक्ते सहसुपा इत्यनेन एव तिङ् इत्यस्य निषेधः तत्रैव कृतः इति अर्थः खलु। पूर्वसिद्धम् इत्युक्ते अत्र पूर्वसिद्धत्वात् इति वदनेन। अतिङ् इति प्रतिषेधः निरर्थकः, यतोहि पूर्वमेव सिद्धं। सुपासमासः इत्युक्ते तिङन्तमेव नास्ति खलु तत्र। सुबन्तम् इति भिन्नं, सुबन्तं सुबन्तेन समस्यते इति स्पष्टतया उक्तम्। अतः अतिङ् इति प्रतिषेधः निरर्थकः अभविष्यत्। तर्हि निरर्थकः शब्दः सूत्रेषु कदापि न भवति। अतः तत्र अतिङ् इति पदं तथापि पाणिनिना स्थापितं। तर्हि आचार्यः किमपि ज्ञापयितुम् इच्छति। किम् इति चेत् अत्र सुप्सुपा इति अधिकारस्य निवृत्तिः अस्ति। अतः तत्र उपपदम् अतिङ् इति सुप्सुपा इत्यस्य अधिकारस्य निवृत्तिः भवति। तर्हि अतिङ् इति पदं पूर्वपदेन, अतिङ् इति पदस्य अन्वयः पूर्वपदेनापि भवति उत्तरपदेनापि भवति। यद्यपि सूत्रे अतिङ् इति पदं प्रथमान्ते वर्तते। अतिङ् उपपदम् अतिङ् इति पदं प्रथमान्तेन वर्तते। तस्य किमस्ति, यद् पदम् उपपदम् अस्ति अतिङ् अपि अस्ति, तस्य उत्तरपदं भवति अतिङ्, उत्तरपदं भवति अतिङ्। अतिङ् इत्यनेन तत्र पर्युदासः तिङ् भिन्नः तिङ् सदृशः कृदन्तः। तर्हि उपपदम् अतिङ् अतिङ्गा सह समस्यते। पूर्वपदम् उपपदम् अतिङ्। अतिङ् इत्युक्ते तत्र तिङ् नास्ति, तिङ् नास्ति। उपपदम् अतिङ् इत्यनेन यद् उपपदं तिङ् नास्ति, उत्तरपदम् अस्ति अतिङ्गा। अतिङ्गा इत्युक्ते कृता इति अर्थः। तत्र पर्युदासः कृद् भिन्नः तिङ् भिन्नः, तिङ् भिन्नः तिङ् सदृशः कः इति चेत् कृत्, कृत्येव। अतः कृतासः उपपदम् अतिङ्, यद् तिङ् नास्ति सुबन्तं कृता अतिङ्गा सह समस्यते, तदेव उपपदसमासः। अग्रे क्षम्यतां, यदि अतिङ् इति शब्दः पूर्वपदे अपि अन्वयः भवति तर्हि तत्र सुबन्तम् इति कथम् अवगन्तव्यं भवतु? यतोहि उपपदम् इति तु उपपदं तु कुत्र उपपदसंज्ञा भवति इति सूत्रेषु उक्तं खलु। सत्यं सत्यं सत्यं। सूत्रेषु उपपदं कुत्र भवति इति उक्तं। तर्हि यदा तत्र तुमुन्नूलौ क्रियायां क्रियार्थायाम् इत्यत्र व्रजतिकारकः इत्यत्र समासः भवति वा, यतोहि व्रजति इत्यस्य उपपदसंज्ञा भवति। तर्हि अतिङ् इति पदम् अत्र उक्तमस्ति सूत्रे। पूर्वपदेन सह अपि अन्वयः इति यदा वदामि तर्हि अतिङ् इत्यस्य अर्थः किं भवितुम् अर्हति तत्र? इदानीं व्रजति इति पदमस्ति, व्रजतिकारकः इत्यत्र समासः भवति वा इति भवत्याः संशयः। सूत्रे उपपदम् अतिङ् इति अत्र उक्तमस्ति। तर्हि अतिङ् इति पदस्य कः अर्थः अस्माभिः स्वीकर्तुं शक्यते एतादृशप्रसङ्गे? अतिङ् इत्यनेन सुबन्तमपि भवितुम् अर्हति, कृदन्तमपि भवितुम् अर्हति किल। व्रजतिकारकः इत्यस्मिन् न, अतिङ् इत्यस्य तत्र अर्थः कः इति वदतु। सुबन्तमपि भवितुम् अर्हति, कृदन्तमपि भवितुम् अर्हति इति वदनस्य अपेक्षया तिङ् भिन्नः तिङ् सदृशः भवेत् इति अस्ति। यदि पूर्वपदे अपि तिङ् भिन्नः तिङ् सदृशः इति वदति चेत् पूर्वपदम् उपपदं कृदन्तं भवेत् इति भवत्याः आशयः। आम्, यतोहि कृदतिङ् इत्यनेन यत् तिङ् नास्ति कृत् एव भवितुम् अर्हति किल। अतः तत्र कथं तत्र सुबन्तं स्वीकर्तव्यम् इति अपि संशयः जायते। यतोहि तत्र तस्य विवरणम् अग्रे उक्तं भगिनि, तस्य विवरणम् अग्रे उक्तमस्ति, पश्यामः। परन्तु भवत्याः संशयः, यदि पूर्वपदम् उपपदं कृदन्तम् इति वदति तर्हि पूर्वपदमपि प्रातिपदिकं भवति खलु। पूर्वपदमपि प्रातिपदिकं भवति,
उत्तरपदमपि प्रातिपदिकं भवति, कृदन्तप्रातिपदिकं, पूर्वपदमपि कृदन्तप्रातिपदिकम्, उत्तरपदमपि कृदन्तप्रातिपदिकम्। इदानीं कुत्रचित् उपपदसमासे पूर्वपदं नकारान्तं वर्तते इति चिन्तयतु खलु, नकारान्तकृदन्तं वर्तते इति चिन्तयतु। तत्र नकारान्तप्रातिपदिकं यदि वर्तते तदानीं तत्र किं भवति इति, पूर्वपदमपि कृदन्तम् अस्ति, अपदम् अस्ति, अपदम्, उत्तरपदमपि कृदन्तम् अस्ति, अपदम् अस्ति। तर्हि पूर्वपदं यदि नकारान्तम् अस्ति तर्हि तत्र न लोपः प्रातिपदिकान्तस्य इत्यस्य प्रसक्तिः न भविष्यति। तदानीं तत्र अनिष्टरूप अपतिः भवति, नकारस्य लोपः न जायते, यतोहि प्रातिपदिकं नकारान्तं वर्तते परन्तु तत्र पदसंज्ञा नास्ति। न लोप प्रातिपदिकान्तस्य इत्यत्र पदसंज्ञा अपि अपेक्षिता खलु। सत्यं सत्यं। अतः तत्र न लोपः न भवति, अतः पूर्वपदं कृदन्तं भवितुं न अर्हति। कृदन्तं भवति चेत् बहुत्र अनिष्टापत्तिः भवति। सत्यम्, अस्तु। तत्तु न भवति, न लोपः प्रातिपदिकान्तस्य इति न वर्तते, प्रवर्तते एव, यतोहि पदमुक्तिं नास्ति। अस्तु, अतः पूर्वपदं कृदन्तं न भवितुम् अर्हति इति। एवं रीत्या कृदन्तं नास्ति इति तर्हि कः अर्थः भवितुम् अर्हति इति चेत् पूर्वपदं तु सुबन्तमेव भवितुम् अर्हति, तदानीमेव न लोपो प्रातिपदिकान्तस्य इत्यस्य अवसरः भवति। अस्तु समीचीनम्। इत्युक्ते अत्र क्रमेण कुत्र दोषः भवति कुत्र दोषः भवति इति विचिन्त्य एतादृश अर्थः आयाति। शास्त्रकारैः एवं चिन्तनं कृत्वा एतादृशनिर्णयः कृतः अस्ति अत्र। अस्तु समीचीनम्। अस्तु उषा भगिनी। वस्तुतः एतत् अतिङ्ग्रहणं सुपा इति अनुवृत्तिं बाधित्वा एतां परिभाषां ज्ञापयति यत् गतिकारक उपपदानां कृत्भिः सह समासः वाच्या प्राक् सुबुत्पत्तेः। अत्र अतिङ् इति पदं ज्ञापयति यत् अस्मिन् समासे उत्तरपदस्य कृदन्तस्य सुबन्तस्य अनिवार्यं नास्ति। तत्र अतिङ् इति पदं ज्ञापयति यत् अस्मिन् समासे उत्तरपदस्य सुबन्तस्य अनिवार्यं नास्ति। उत्तरपदे सुबन्तस्य न सुबन्तत्वं। भगिनी क्षम्यतां। यत्र अतिङ् इति पदं ज्ञापयति यत् अस्मिन् समासे उत्तरपदस्य सुबन्तत्वम् अनिवार्यं नास्ति। उत्तरपदे सुप्रत्ययस्य उत्पत्तिः भवेत्, उत्तरपदे सुप्रत्ययस्य उत्पत्तिः भवेत् इति अपेक्षां विना एव समासः भवति। अतिङ् इति पदं सुपा इत्यस्य विशेषणत्वेन सुप् अधिकारस्य निवृत्तं करोति, येन उत्तरपदस्य सुबन्तत्वात् पूर्वमेव उपपदेन सह समासः सिद्ध्यति। प्रयत्नं करोमि भगिनि, पुनरेकवारं पठित्वा वदामि। वस्तुतः एतत् अतिङ्ग्रहणं सुपा इति अनुवृत्तिं बाधित्वा एतां परिभाषां ज्ञापयति यत् गतिकारक उपपदानां कृत्भिः सह समासः वाच्या प्राक् सुबुत्पत्तेः। अस्तु, वयं दृष्टवन्तः अतिङ्ग्रहणं सुपा इति समासः वाच्यः इति भवेत्, वाच्यान समासः वाच्यः प्राक् सुबुत्पत्तेः। गतिकारक उपपदानां कृत्भिः सह समासः वाच्या प्राक् सुबुत्पत्तेः। परिभाषा वयं पूर्वं दृष्टवन्तः। वाच्यः किम् उक्तं भगिनि? वाच्या खलु? वाच्या न वाच्यः, समासः वाच्यः। ओ, वाच्या इति अत्र मुद्रणदोषः अस्ति इति। अस्तु क्षम्यताम्। ओके, समासः वाच्यः। अस्तु, गतिकारक तत् परिभाषा वयं पूर्वं दृष्टवन्तः। सूत्रे उपपदम् अतिङ् इति सूत्रे अतिङ्ग्रहणं सुपा इति अनुवृत्तिं बाधित्वा
एतां परिभाषां ज्ञापयति इति वयं पूर्वपरिच्छेदे दृष्टम्। इदानीम् अत्र अतिङ् इति पदं ज्ञापयति यत् अस्मिन् समासे उत्तरपदस्य सुबन्तस्य अनिवार्यं नास्ति। उपपदम् अतिङ् इति अत्र सूत्रे अतिङ् इति पदम् उत्तरपदस्य सुबन्तत्वम् अनिवार्यं नास्ति। उत्तरपदस्य सुबन्तत्वम् अनिवार्यं नास्ति। अस्तु, उत्तरपदस्य सुबन्तत्वं नास्ति, सुबन्तत्वम् अनिवार्यं नास्ति इत्युक्ते उत्तरपदम् अतिङ् इति ग्रहणेन अतिङ् इति पदं ज्ञापयति वा उत्तरपदं कृदन्तम् इति वयं दृष्टवन्तः। उत्तरपदस्य सुबन्तत्वम् अनिवार्यं नास्ति। ततो देन् अनिवार्यम् इत्युक्ते देन् सुप्सुपा इति अधिकारः नास्ति इति वयं पूर्वं दृष्टवन्तः खलु। सुप्सुपा इति देन् सुबन्तत्वम् अनिवार्यं नास्ति इत्युक्ते देन् सुबन्तं भवेत् नाट् भवेत्, सुबन्तम् अपि भवितुम् अर्हति इति चेत् सुबन्तमपि भवितुम् अर्हति इति न, तत्तु अनन्तरम् अनिवार्यं नास्ति इत्युक्ते इट्स् नाट् नेसेसरी दट् उत्तरपदं शुड् बि सुबन्तम् इत्येव ज्ञापयति। अस्तु, ओके, कृतन्तमेव भवेत् इति वयं पूर्वं दृष्टवन्तः। दट्स् व्हाई वास् कन्फ्यूस्ड्। अस्तु, अनिवार्यं नास्ति इति चेत् सुपा इति न भवेत् एव, सुबन्तं न भवेत्। सुबन्तम् इत्युक्ते अत्र अन्यपि विषयः अस्ति यत् कतिकारक-उपपदानां कृद्भिः सह समासः सुबुत्पत्तेः प्राक् इति या परिभाषा वर्तते सा परिभाषा नित्या नास्ति। अतः एव अत्र इत्युक्ते सर्वत्र प्रवर्तते इति नास्ति, कुत्रचित् इष्टरूपं न लभ्यते इति कृत्वा कुत्रचित् न प्रवर्तते। अतः यत्र प्रवर्तते सामान्यतया उत्तरपदं कृदन्तं भवेत्, सुबन्तं न भवेत्, परन्तु कुत्रचित् सुबन्तं भवितुम् अर्हति। अतः इयं परिभाषा अनित्या। आं भगिनि, वयं दृष्टवन्तः, व्याघ्री कृते अपि वयं दृष्टवन्तः। अस्तु, आम्, उत्तरपदे सुप्रत्ययस्य उत्पत्तिः भवेत्, उत्तरपदे सुप्रत्ययस्य उत्पत्तिः भवेत् इति अपेक्षां विना एव समासः भवति। अस्तु, अतिङ् इति पदं सुपा इत्यस्य विशेषणत्वेन सुप् अधिकारस्य निवृत्तिं करोति, येन उत्तरपदस्य सुबन्तत्वात् पूर्वमेव उपपदेन सह समासः सिद्ध्यति। उपपदेन कृदन्तेन सह एव उत्तरपदं भवेत्, उत्तरपदं कृदन्तम् एव भवेत्, सुब् उत्पत्तेः प्राक् एव इति सुब् अधिकारस्य निवृत्तिं करोति। अस्तु, सो उपपदम् अतिङ् सुबन्तं पूर्वपदं, तिङ् भिन्न तिङ् सदृश उपपदेन सह इति उत्तरपदस्य कृदन्तेन सह इति। पूर्वपदम् उपपदम् अतिङ् इत्यनेन सुबन्तं भवेत्, उत्तरपदं तिङ् भिन्न तिङ् सदृश उपपदेन कृदन्तेन सह इति उत्तरपदं सह समासः भवति, उपपदसमासः। अस्तु, समीचीनं भगिनि। वस्तुतः सूत्रेण एव एतादृश अर्थः लब्धः अस्ति। अतिङ् इति पदेन एव उपपदं सुबन्तं कृदन्तेन प्रातिपदिकेन समस्यते इति अर्थः अस्माभिः लब्धः। तथापि स्पष्टीकरणार्थं परिभाषा अपि वर्तते। गतिकारकभूतानां कृत्भिः सह समासवचनं प्राक् सुबुत्पत्तेः इति परिभाषा अपि वर्तते। तया परिभाषया अपि समानः अर्थः एव लभ्यते। अतिङ् इति पदेन यः अर्थः लब्धः सः एव अर्थः अत्रापि लभ्यते। अतिङ् इति पदस्य अन्वयः पूर्वपदेन उत्तरपदेन अपि, तर्हि उत्तरपदे सर्वदा सुबन्तत्वं भवेत् एव इति नियमः नास्ति। तत्र प्रातिपदिकं कृदन्तप्रातिपदिकम् अपि भवितुम् अर्हति। यथा व्याघ्री इत्यत्र अश्वप्रीति इत्यत्र तु उत्तरपदं कृदन्तमेव भवेत्, सुबन्तं भवति चेत् अश्वप्रीति इति शब्दः न लभ्यते। अतः तत्र कृदन्तप्रातिपदिकमेव भवेत्। परन्तु अन्यत्र कुत्रचित् उत्तरपदं
कृदन्तं भवति चेत् तत्र क्लेशः भवति इति कृत्वा तत्र उत्तरपदं सुबन्तमपि भवितुमर्हति केषुचित् स्थलेषु, यतोहि इयं परिभाषा अनित्या इति। अग्रे गच्छामः। अनिमा भगिनी पठति वा? आम् आं भगिनि। इदानीं यदा उपपदमतिङ् इति सूत्रे सुपा इत्यस्य अनुवृत्तिः न भविष्यति तदा कारको व्रजति, कर्तुं व्रजति इत्यत्र सुबन्तयोः इत्युक्ते कारकः कर्तुम् इति पदयोः तिङन्तेन व्रजति इति उपपदेन सह समासः प्राप्तो भविष्यति। अस्य समासस्य वारणाय एव अतिङ् इति ग्रहणस्य चरितार्थता अथवा सफलता भविष्यति, यतोहि अस्मिन् सूत्रे विद्यमानस्य अतिङ् इति पदस्य सामर्थ्यादेव सुबन्तस्य तिङन्तेन सह समासः न जायते। एषा तु ज्ञापकस्य स्वांशोचरितार्थता सेल्फ् व्यालिडेशन् अभवत्। किन्तु अस्य ज्ञापनस्य अन्यत् फलं किं भवति? इदानीं वयं दृष्टवन्तः यदा कारकः व्रजति, कर्तुं व्रजति इति भवति, तत्र कारकः कर्तुम् इति सुबन्तमस्ति, व्रजति इति तिङन्तमस्ति। तर्हि अतिङ् इति न उक्तं चेत् व्रजति इति तिङन्तमपि तेन अपि सह समासः भविष्यति। अतः अतिङ् इति ग्रहणस्य सफलता भविष्यति, यतोहि अस्मिन् अनेन अतिङ् इति पद उच्चारणेन एव तत्र समासः न भवति इति वयं दृष्टवन्तः। अतः अत्र ज्ञापकं भवति, इत्युक्ते व्यर्थं चेत् ज्ञापकम् इति अस्ति। तत् ज्ञापकस्य स्वांशे चरितार्थता भवति, इत्युक्ते तद् समीचीनम् इति वयम् अनुभोक्तुं शक्नुमः इति एतेन। तदेव अस्ति किल भगिनि? इत्युक्ते सूत्रे अतिङ् इति पदमस्ति, तस्य पूर्वपदेन सह अपि अन्वयः, उत्तरपदेन सह अपि अन्वयः इति मया उक्तं। यदि अतिङ् इति पदस्य अन्वयः पूर्वपदेन सह न भवति, केवलम् उत्तरपदेन सह एव भवति इति चिन्तयतु, तर्हि पूर्वपदम् उपपदम्, इदानीं सुप् इत्यस्य अधिकारः नास्ति, तर्हि पूर्वपदम् उपपदम् उत्तरपदं कृदन्तम् इति वयं वदामः चेत्, पूर्वपदम् उपपदम् इति वदति चेत् तर्हि तिङन्तमपि भवितुमर्हति खलु उपपदम्। तर्हि उपपदं तिङन्तमपि भवितुमर्हति। तर्हि व्रजति कारकः इत्यत्र समासः प्राप्यते, यतोहि पूर्वपदम् उपपदं सुबन्तं सुप् इति अधिकारः निवृत्तः, पूर्वपदम् उपपदम्, उत्तरपदं कृदन्तम्, यतोहि उत्तरपदम् अतिङ्गा इत्यनेन उत्तरपदं कृदन्तम् इति अर्थः आयाति। तर्हि पूर्वपदम् उपपदं चेत् तत्र तिङन्तमपि भवितुमर्हति। तर्हि व्रजति कारकः, व्रजति इति उपपदं, कारकः इति कारक इति तत्र प्रातिपदिकं, कृदन्तप्रातिपदिकं, तर्हि व्रजति कारक इत्यत्र समासः प्राप्यते। परन्तु तादृशस्थले अपि समासः न भवेत् खलु, व्रजति कारक इत्यत्र समासः नास्ति। अतः अतिङ् इति पदस्य अन्वयः पूर्वपदेन अपि भवेत्, तर्हि उपपदं यदुपपदं तिङन्तं नास्ति इत्यर्थः, यदुपपदं तिङन्तं नास्ति। अतः तुमुन्नूलौ क्रियायां क्रियार्थायाम् अथवा माङ्गीलुङ्गी इत्यत्र एतादृशस्थलेषु यत्र वस्तुतः तुमुन्नूलौ क्रियायां क्रियार्थायाम् इति सूत्रं वयं पश्यामः चेत्, तादृशस्थलेषु यत्र उपपदं तिङन्तपदं भवति, तादृशस्य तिङन्तपदस्य उपपदस्य कृदन्तेन समासः न भवति इति कृत्वा पूर्वपदेन सह अपि अन्वयः भवेत्। अतः एव उपपदम् अतिङ्गा इति तृतीयान्तं यदा सः सुपा अस्ति, तृतीयान्तं रूपमपि तस्य नास्ति। अतः अत्र किम् उक्तम्, अतिङ् इति लक्षणार्थम् उक्तमस्ति। अतिङ् इत्युक्ते प्रथमान्तमेव भवेत् इति नास्ति अत्र सूत्रे,
तदपि अग्रे उच्यते अतिङ् इति पदं तत्र उपलक्षणम् अस्ति पूर्वपदेन अपि भवितुमर्हति उत्तरपदेन अपि भवितुमर्हति अत्र पूर्वपदेन अपि अन्वयः अपेक्षितः अस्ति नो चेत् पूर्वपदम् उपपदसंज्ञकम् अत्र तिङन्तं भवितुमर्हति तिङन्तं भवति चेत् क्लेशः भवति अतः अतिङ् इति पदस्य अन्वयेन उपपदं यत् तिङन्तं नास्ति इति अर्थः वस्तुतः पूर्वपदेन सह प्रसज्यप्रतिषेधः ग्राह्यः उत्तरपदे तु पर्युदासः भगिनी व्रजति इति पदस्य उपपदसंज्ञा केन सूत्रेण प्राप्यते तृण् क्रियायां तत्रोपपदं सप्तमीस्थं तत्रोपदं सप्तमीस्थम् इत्युक्ते यद् सप्तमी विभक्त्यां वर्तते यद् पदं सप्तमी विभक्त्यां वर्तते यथा अत्र क्रियायां क्रियार्तायां तुमुन्नुलौ इति सूत्रं क्रियायां क्रियार्तायाम् इति पदं सप्तमी विभक्त्यां वर्तते क्रियायां तस्य विशेषणमस्ति क्रियार्तायां द्वयमपि सप्तमी विभक्त्यां वर्तते अत्र व्रजति एव क्रियार्ता क्रिया क्रियार्ता क्रियार्ता क्रियायां सत्यां धातुतः तुमुन्नुलौ प्रत्ययो भवतः तर्हि व्रजति इति क्रियार्था क्रिया वर्तते तद् उपपदरूपेण विद्यते चेत् कृ धातुतः नूल् प्रत्ययः विधीयते कारक इति शब्दः लभ्यते तर्हि तत्र व्रजति इति उपपदसंज्ञकं तिङन्तं पदं तस्य कारक इति कृदन्तप्रातिपदिकेन समासः भवति वा इति प्रश्ने सति अतिङ् इति पदस्य पूर्वपदेन अन्वयः नास्ति चेत् तत्रापि समासः भवितुम् अर्हति किन्तु अत्र समासः नेच्छति कारकः व्रजति इति पृथक् पदमस्ति समासः नास्ति सत्यं पदमस्ति चेदपि अत्र न समस्यते तिङन्तम् उपपदेन सह न समस्यते धन्यवादः भगिनि अग्रे शुभदा भगिनी पठितुमिच्छति वा आं भगिनि पठामि भाष्यकारः कथयति अस्य ज्ञापनस्य फलम् एतदेव अस्ति यत् गतिकारकोपपदानां कृद्भिः सह समासो भवति इति एषा भाषा परिभाषा न कर्तव्या भवति अर्थात् गतिकारकोपपदानां कृद्भिः सह समासवचनं प्राक् सुबुत्पत्तेः इति या परिभाषा अस्ति सा पृथक् वक्तव्या न भवति अपि तु अस्मादेव ज्ञापकात् सिद्ध्यति अस्याः परिभाषायाः अर्थः अस्ति गतिकारक उपपदानां कृदन्तैः सह यदि समासः भवति तर्हि सः समासः सुबन्तेन सह न भूत्वा सुबुत्पत्तेः पूर्वमेव कृदन्तेन एव जायते अभूत्वा इति लेखितव्यम् अभूत्वा सुबन्तेन सह अभूत्वा न भूत्वा इति अस्ति खलु न भूत्वा इति न वक्तव्यम् अभूत्वा अस्तु ओके तर्हि अत्र पूर्वस्मिन् परिच्छेदे यत् अस्ति यत् उपपदम् अतिम् इति सूत्रे सुपा इत्यस्य अनुवृत्तिः न भवति अपि च अतिङ् इत्यस्य उभयोः उपपद पूर्वपद अपि च उत्तरपदाभ्यां सह तस्य अन्वयः भवति उत्तरपदे तु पर्युदासः इति स्वीकर्तव्यं यतोहि अतिङ् इति कृदन्तेन सह इति पूर्वपदे तु पर्युदासः भवेत् यतोहि तत्र अतिङ् नाम तिङ् नास्ति इति एव तस्य अन्वयः तर्हि तत्र व्रजति इति तिङन्तम् अस्ति चेत् तत्र तस्य समासः न प्राप्तः इति तस्य साक्षात् फलं भवति किन्तु तस्य अतः अतिङ् इति कथनेन एव तस्य सुप् सुपा इत्यस्य वारणं जायते निवार्यते
अतः तस्य स्वस्य एव तत्र चरितार्थता भवति, तेन एव अर्थः ज्ञायते यत् उभयोः स्थलयोः तत्र अतिङ् इत्यस्य अन्वयः भवति, अपि च सुप् सुपा इत्यस्य निवारणं भवति। किन्तु अस्य ज्ञापनस्य अन्यत् फलं किम् इति चेत् अस्य फलस्य ज्ञापनस्य फलम् एतदेव अस्ति यत् अस्माभिः एका परिभाषा पठिता आसीत्, गति कारक अपि च उपपदानाम् इत्येतेषां त्रयाणां कृदन्तैः सह यदा समासः भवति तदा सः समासः कृदन्तेन एव सह भवति, न तु सुबन्तेन सह, नाम सुबुत्पत्तेः प्राक् एव भवति। किन्तु यदा अतिङ् इति वयं वदामः तदा तेन एव ज्ञायते यत् तत्र उत्तरपदं तु कृदन्तं भवेत्, पूर्वपदं तु अतिङ् नाम तिङन्तेन सह न भवेत्। तर्हि अत्र कृदन्तेन एव समासः भवति इति अतिङ् इति वदनेन एव ज्ञायते। तर्हि गतिकारकोपपदानां कृद्भिः सह समासः भवति इत्यस्य प्राक् सुबुत्पत्तेः इत्यस्य परिभाषायाः आवश्यकता एव नास्ति। तत्र अतिङ् इति कथनेन एव तस्य कार्यभागः सिद्ध्यति इति तस्य अर्थः मया अवगतः। परन्तु अत्र गति अपि च कारक इत्यनयोः कृते तु एषा परिभाषा भवेत् किल। उपपदानां तु अवगतं, तत्र अतिङ् इति अस्ति, अतः गति इत्यस्य अपि न आवश्यकं, गति इत्यस्य अपि न आवश्यकं, यतोहि अपकर्षः भवति खलु अतिङ् इति पदस्य। कुगतिप्रादयः इत्यत्र अतिङ् पदस्य अपकर्षः भवति, अतः गति इत्यत्रापि न भवेत्, उपपदम् इत्यत्रापि न भवेत्, परन्तु कारकम् इत्यत्र भवितुमर्हति। परन्तु एषा परिभाषा तु लोके प्रसिद्धा वर्तते। यद्यपि अस्मिन् सूत्रे अस्य आवश्यकता नास्ति इत्येव अर्थः। आम् सत्यम्। अग्रे पठामि वा, कोऽपि पठति? अग्रे अन्ये कोऽपि पठति वा? धन्यवादः। धन्यवादः। अस्तु, अरुणा भगिनी अग्रे पठति वा? भगिनि, इदानीं पश्यन्तु, भाष्यकारः तु सः सुप् सुप इति सूत्रस्थयोः द्वयोः अपि पदयोः सुप् तथा सुप इत्यनयोः निवृत्तिं करोति। किन्तु तयोः निवृत्तौ सप्तमी अपि सत्यमपि उपपद इति सत्यामपि उपपद इति महासंज्ञायाः सामर्थ्यात् पूर्वपदं सुबन्तम् एव तिष्ठति। उपपद इत्यस्य व्युत्पत्तिः अस्ति उपसमीपे उच्चारितं पदम् उपपदम्। ओके, प्रयत्नं करोमि। भाष्यकार वदति सः सुप किमर्थं सूत्रस्थयोः द्वयोः भवति? सूत्रे सः सुप इति सूत्रे अनुवृत्तिसूत्रे सुप् सुपा इति पदद्वयं वर्तते। ओके, तयोः द्वयोः अपि निवृत्तिः इति भाष्यकारेण उक्तम्। किन्तु तयोः निवृत्तौ सत्यं, यद्यपि तयोः निवृत्तिः भवति वदति चेत् उपपद इति महासंज्ञायाः सामर्थ्यात् सुबन्तम् एव तिष्ठति। यथा मया प्रतिपादितं पूर्वपदं सुबन्तमेव भवितुम् अर्हति। तिङन्तं यथा तत्र व्रजतिकारक इत्यत्र तिङन्तं कृदन्तप्रातिपदिकेन समस्यते वा इति चेत् तादृशं नास्ति। अत्र उपपदम् इति महासंज्ञा कृता पाणिनिना, अतः तस्याः संज्ञायाः सामर्थ्यात् एव पूर्वपदं सुबन्तमेव भवेत्
यदि पूर्वपदं तिङन्तम् अस्ति चेत् तत्र व्रजतिकारक इत्यत्रापि समासः लभ्यते, समासः प्राप्यते, तत्तु अनिष्टापत्तिः। व्रजतिकारक इति समासः न दृश्यते लोके। ओके। उपपदम् इति संज्ञा वर्तते, उपपदम् इत्यस्य अर्थः, उपपदम् इति तत्र अव्ययीभावसमासः अपि वर्तते। उपं समीपे, पदस्य समीपं, समीपम् उच्चारितं पदम्। So Bhashyakara says there are two atra padadvayam asti saha supa padayoho nivarti karoti nivartam निवृत्ति भवति सः उपपदातिङ् अत्र सः सुपा इति अनुभूति न भवति, किन्तु तयोः निवृत्त्यामपि उपपद इति उपपद पूर्वपदं सुबन्तम् एव भवति। ओके भगिनि, उपपदम् इत्युक्ते उपसमीपे उच्चारितं पदम् उपपदम् अव्ययीभावसमासः। अस्तु, समीचीनं। तर्हि अग्रिमपरिच्छेदं तत्र किं? सुभदा भगिनी भवती पठतु। अस्तु। पूर्वपक्षी अष्टाध्यायी सूत्रेषु अनुवृत्तिसम्बद्धाम् एकां सूक्ष्मां व्याकरणशङ्काम् उपस्थापयति। तत्र शङ्का इत्थं वर्तते यत् अतिङ् इति पदं प्रथमा विभक्तौ निर्दिष्टम् अस्ति, अतः परिभाषानुसारं समासाधिकारे प्रचलतः सः सुपा इति सूत्रस्य प्रथमान्तस्य सुप् इत्यस्य एव पदस्य निवृत्तिः बाधः भवेत्। परन्तु तेन सह प्रयुक्तस्य तृतीयान्तस्य सुपा इति पदस्य निवृत्तिः कथं भवेत्? यतोहि समानविभक्तिकयोः एव बाध्यबाधकभावः लोके शास्त्रे च प्रसिद्धः। अस्याः शङ्कायाः निराकरणं कुर्वन् सिद्धान्ती ब्रूते यत् एषा आशङ्का सर्वथा असङ्गता अस्ति, यतः अत्र सूत्रे अतिङ् इति पदं केवलं कस्यचित् एकस्य पदस्य बाधाय न प्रयुक्तम्, अपि तु तत् सामान्यरूपेण कृत्स्नस्य सुबधिकारस्य निवृत्त्यर्थम् एकम् उपलक्षणं ज्ञापकं वा सूचकं वर्तते। यदा उपलक्षणत्वेन कस्यचित् पदस्य ग्रहणं भवति तदा तस्य सम्बन्धात् तदधिकारे स्थितानां सर्वेषामेव पदानां निवृत्तिः जायते। अतः अत्र प्रथमान्तस्य सुप् इत्यस्य तथा तृतीयान्तस्य सुपा इत्यस्य द्वयोः अपि पदयोः अनुवृत्तिः अपगच्छति, येन गतिकारक उपपदानां सुबुत्पत्तेः प्रागेव कृद्भिः सह समासः अविघ्नं सिद्ध्यति। तर्हि भाष्यकारः तु सः सुपा सुप्सुपा इति द्वयोः अपि पदयोः निवृत्तिं करोति, परन्तु अत्र उपपद इति महासंज्ञायां पूर्वपदं सुबन्तम् इति एव तिष्ठति, यतोहि उपपद इति उपसमीपे उच्चारितं पदम् उपपदम्। इदानीं तत्र अन्या एका शङ्का भवति यत् अतिङ् इति पदं प्रथमा विभक्तौ अस्ति, तर्हि सुप् सुपा सः सुपा इति सूत्रे यः प्रथमान्तं पदं सः इति क्षम्यतां सुप् इति, तर्हि तस्य एव निवृत्तिः भवेत्, यतोहि अतिङ् इति प्रथमा विभक्तिः अस्ति, सुप् इति अपि प्रथमा विभक्तौ अस्ति, तर्हि अतिङ् इति प्रथमा विभक्तिपदेन सुप् इति प्रथमा विभक्तिपदम् एव तस्य बाधकं भवेत्। परन्तु तेन सह सुपा इत्यस्य अपि निवृत्तिः भवति इति भाष्यकारः वदति। तत् कथम् इति एकः प्रश्नः भवति, यतोहि समानविभक्तिकयोः एव बाध्यबाधकभावः अस्ति इति लोके शास्त्रे प्रसिद्धः अस्ति, यतोहि अत्र तु सुप् इति प्रथमान्तं सुपा इति तु तृतीयान्तम्, अस्य उभयोः कथम् अत्र निवृत्तिः भवति इति शङ्का भवति। तर्हि तस्य शङ्कायाः निराकरणं सिद्धान्तिनः कुर्वन्ति। किमिति चेत् अतिङ् इति पदं
उपलक्षणात्मकम् अस्ति, उपलक्षणत्वेन अस्य अतिङ् इति पदस्य ग्रहणं भवेत्। तत्तु एकं लक्षणमस्ति, नाम सिम्बलिकलि विसे सिम्बल् इति, तर्हि एकं चिह्नम् अस्ति उपलक्षणम् इति। तस्य सुप् इत्यनेन सह एव अथवा सुपा इत्यनेन एव सह इति नास्ति, तत्तु केवलं तस्य एकं निर्देशः भवति यत् उपलक्षणं भवति यत् अतिङ् इत्यनेन एकं सूचना एव वर्तते, सूचकम् एव भवति। तर्हि तेन उपलक्षणत्वेन यदा तस्य ग्रहणं भवति तदा तेन सम्बन्धेन ये केपि यानि कानि पदानि सन्ति तेषां सर्वेषामेव निवृत्तिः तत्र जायते। यतोहि उपलक्षणं नाम तत् केवलं निर्दिष्टं करोति यत् तादृशानि पदानि सन्ति चेत् तेषां निवृत्तिं कुर्वन्तु इति एकं निर्देशः भवति उपलक्षणत्वेन। अतः यदा अतिङ् इति उक्तमस्ति उपलक्षणत्वेन, तर्हि सुप् इत्यस्य अपि निवृत्तिः भवति, सुप्पा इत्यस्य अपि निवृत्तिः भवति। तर्हि द्वयोः निवृत्तिः अनुवृत्तिः रूपेण ये पदद्वयं भवति सुप् सुपा इति, द्वयोः अपि अनुवृत्तिः अपगच्छति, येन गतिकारक उपपदानां सुबुत्पत्तेः प्रागेव कृद्धिः स समासः इति अविघ्नं सिद्ध्यति। अत्र केवलं सुप् इत्यस्य एव निवृत्तिं कृत्वा सुपा इति तत्रैव तिष्ठति, तर्हि पुनः कृद्भिः एव सह समासः इति कथं भवति इति सर्वाः शङ्काः अत्र अपह्रियन्ते। तर्हि अतः गतिकारक उपपदानाम् इति या परिभाषा अस्ति सा तु स्वयमेव अत्र सिद्धा भवति, तस्य अपि निर्विघ्नं तस्य चरितार्थं भवितुम् अर्हति इति। समीचीनमस्ति। इत्युक्ते तत्र एतादृशी शङ्का तु स्वाभाविकी वर्तते, यतोहि सूत्रे अतिङ् इति एकमेव पदम् अस्ति, प्रथमविभक्त्याम् अस्ति। वयं जानीमः तत्र सूत्रे समासविधायकसूत्रेषु प्रथमाविभक्तेः कश्चन विशेष अर्थः भवति खलु। अतः उपपदम् इत्युक्ते प्रथमाविभक्तिं समास उपसर्जनम् इत्यनेन तस्य उपसर्जनसंज्ञा भवति। उपपदम् अतिङ्, अतिङ् इति पदम् उपपदम् इत्यस्य विशेषणम् इति वयं स्वीकुर्मः चेत् एतद् द्वयोः समानविभक्तिकत्वं वर्तते। अतः उपपदस्य एव तत्र अतिङ् इति पदेन सह अन्वयः, तर्हि अतिङ् इत्यनेन तिङन्तं नास्ति इति किमपि वयं वदामः चेत् तत्र कथम् उत्तरपदेन सह तस्य अन्वयः इति एतादृशी शङ्का जायते। तर्हि अन्ततो गत्वा किम् अस्ति इति चेत् उपपदं सुबन्तं कृदन्तेन समस्यते इति एतादृश अर्थः कदा लभ्यते इति चेत् एतादृशक्रमेण एव एतादृशतर्कः वयं कुर्मः चेत् तदानीमेव लभ्यते। अतः अत्र अतिङ् इति पदं केवलम् उपलक्षणत्वेन अत्र स्वीकृतं, तस्य अन्वयः पूर्वपदेन अपि भवति उत्तरपदेन अपि भवति, अपि च सुप्सुपा इत्यस्य सम्पूर्णतया अधिकारस्य निवृत्तिः अस्ति। अतिङ् इत्यनेन समग्रतया सुप्सुपा इत्यस्य निवृत्तिः अस्ति, केवलम् एकस्य अंशस्य नास्ति। समग्रतया सुबधिकारस्य निवृत्त्यर्थमेव अतिङ् इति पदं तत्र स्वीकृतमस्ति उपलक्षणत्वेन। तस्य केवलम् उपपदम् इत्यनेन सह एव अन्वयः इति अर्थः नास्ति। सत्यम्। ओके, कोऽपि प्रश्नः अस्ति वा तावता? ओके, उमा भगिनी पठितुमिच्छति वा? पठामि भगिनि, श्रूयते वा? आं श्रूयते। अस्य परिभाषायाः अस्याः उपपदस्य यद् असंज्ञाया सुबन्तत्वस्य इत्युक्ते पूर्वपदम् उपपदं सुबन्तं भवेत् इति उक्तं खलु।
एता तत्र वंशी भगिन्या पृष्टं किमर्थं पूर्वपदम् उपपदं सुबन्तं भवेत् कृदन्तमेव भवतु इति तदस्य उत्तरम् अत्र अस्ति। फलम् एतत् भवति यत् राजयुद्ध्वा कर्मकारः इत्यादिषु रूपेषु पदन्तत्वात् न लोपः पदान्तत्वात् पदान्तत्वात् न लोपः प्रातिपदिकान्तस्य इति सूत्रेण राजन् कर्मन् इत्यनयोः नकारस्य लोपः सिद्ध्यति। ओके, राजन सिद्ध्यति यतोहि पदत्वं नास्ति। सरि पदत्वं वर्तते। अयं न लोपः येधानाहारको भृजति इत्यत्र न भवति, यतोहि अत्र अतिङ् इति निषेधकारणात् समास एव न जायते। समास अभावात् अत्र एधान् इति पदं प्रातिपदिकसंज्ञकं न भवति। अतः तस्य नकारस्य लोपः अपि न जायते। गतिसंज्ञकम् अपि अव्ययत्वात् सुप् लुकि कृते पदम् एव तिष्ठति। एवं निष्कर्षः सुपा इत्यस्यैव निवृत्तिः भवति, न तु सुप् इत्यस्य। अवसानम् अवगतं भगिनि? तत्र किं विजयलक्ष्मी भगिनी सायं करोति वा? प्रयत्नं करोमि। अस्याः उपपदस्य पदसंज्ञायाः सुबन्तत्वस्य फलम् एतद् भवति यत् राजयुद्ध्वा चर्मकारः इत्यादिषु रूपेषु पदान्तत्वात् न लोपः प्रातिपदिकान्तस्य इति सूत्रेण राजन् चर्मन् इत्यनयोः नकारस्य लोपः सिद्ध्यति। अत्र राजन् अपि च नकारान्तपदानां न लोपप्रातिपदिकान्तस्य इति सूत्रेण यदा समासः भवति तदा पदान्तस्य नकारस्य लोपः भवति, अपि च समासात् पूर्वमेव लोपः भवति। अतः राजन् योगः युद्ध्वा इति कृदन्तं वा भगिनि? युद्ध्वा कृदन्तमेव। अस्तु, चर्मन् कारः, तत्र तु कारः इति कृदन्तम् अवगच्छामि। युद्ध्वा युद्ध्वा प्रत्ययन्तशब्दः अस्ति खलु, कृदन्तमेव खलु, द्वा प्रत्ययन्तशब्दः। ओ अस्तु अस्तु। अतः तत्र नकारस्य लोपः कृत्वा समासः सिद्ध्यति, यतोहि तत्र राजन् चर्मन् इति नकारान्त प्रातिपदिकं यस्य पदसंज्ञा भवति इति अस्ति। अतः तत्र नकारस्य लोपः भवति। परन्तु एधानाहारको व्रजति इत्यत्र अतिङ् इति निषेधः कारणात् अत्र एधानाहारको व्रजति इत्यत्र एधान् इति नकारान्तं पदं यस्य प्रातिपदिकसंज्ञकं नास्ति। अतः अत्र नकारस्य
अतिङ् इति उक्तत्वात् अत्र नकारस्य लोपः न भवति। गतिसम्यकम् अपि अव्ययत्वात् सुप् लुकि कृते पदम् एव तिष्ठति। अत्र एधान् इति कीदृशं इन्धनम् अव्ययं नास्ति खलु? नास्ति। अस्तु, एधान् इति पदं प्रातिपदिकसम्यकं न भवति। अतः अत्र प्रातिपदिकसम्यकं नास्ति इति कृत्वा केवलं पदसंज्ञा अस्ति इति कारणात् अत्र नकारस्य लोपः न जायते। इत्युक्ते एदान् आहारक व्रजति इत्यत्र समासः एव नास्ति वस्तुतः। एदान् इति पदं समासस्य अंशः नास्ति, अतः तत्र न लोपः प्रातिपदिकान्तस्य इत्यस्य प्रसङ्गः एव नास्ति। एदान् इति वस्तुतः पदम् अस्ति, परन्तु प्रातिपदिकं नास्ति। एदान् इति साक्षात् सुबन्तम् अस्ति, अतः तत्र न लोपः प्रातिपदिकान्तस्य इत्यस्य आवश्यकता नास्ति। परन्तु समासे एव नकारान्तपदम् अस्ति, प्रातिपदिकम् अस्ति चेत् पूर्वपदस्य सुपः लुक् भवति खलु, सुपधातुप्रातिपदिकयोः इत्यनेन। राजन् योगः युद्ध्वा इत्यत्र पूर्वपदे यद् सुप् अस्ति तस्य लोपः भवति। यदि इदानीं राजन् इति पदमपि अस्ति, प्रातिपदिकमपि अस्ति, तर्हि तत्र न लोपः प्रातिपदिकान्तस्य इत्यनेन न लोपः भवेत् खलु। यदि तत्र राजन् इति पूर्वपदं, तत्र राजन् इत्यत्र पूर्वपदं कृदन्तम् इति वयं वदामः, तर्हि कृदन्तम् इति चेत् तत् प्रातिपदिकमेव भवति, परन्तु पदं न भवति। सत्यम्। अतः पूर्वपदमपि सुबन्तमेव भवति। यद्यपि वयं वदामः सुप्सुप इत्यस्य निवृत्तिः इति वयं वदामः, अन्ततो गत्वा निष्कर्षः कः इति चेत् पूर्वपदं तु सुप् एव भवेत्। तत्र पूर्वपदस्य निवृत्तिः वस्तुतः अन्ततो गत्वा नास्ति, केवलम् उत्तरपदं सुबन्तं न भवेत्, उत्तरपदं कृदन्तं भवेत् इति एव अन्ततो गत्वा। आफ्टर् डूयिङ्ग् आल् दिस् सर्कस् अन्ततो गत्वा निर्णयः कः इति चेत् पूर्वपदं सुबन्तम् उपपदम्, उत्तरपदं कृदन्तं प्रातिपदिकं, तावदेव निष्कर्षः। अतः केवलं सुपा इत्यस्य निवृत्तिः भवति चेत् अपि पर्याप्तम् इति वा? इति एवं निष्कर्षः कः इति चेत् सुपा इत्यस्य निवृत्तिः भवति चेदपि पर्याप्तं। परन्तु शास्त्ररीत्या वयं पश्यामः चेत् सुप्सुपा इति अधिकारः तत्र अतिङ् इति उपलक्षणम्, अतः सम्पूर्णतया निवृत्तः भवति। अनन्तरं पूर्वपदम् उपपदं तत्र तिङ् न भवितुम् अर्हति। तिङ् भवति चेत् व्रजतिकारकः इत्यत्र समासः लभ्यते, अतः तिङ् न भवितुम् अर्हति, अतः सुप एव भवेत्, अतः पूर्वपदं सुबन्तम् उपपदं भवेत् इति अर्थः यदा आयाति तदानीं पूर्वपदस्य सुप् इत्यस्य निवृत्तिः मास्तु इति एव अर्थः गत्वा। एतस्य अर्थः न अवगच्छामि। गतिसम्यकम् अपि अव्ययत्वात् अस्तु, गतिसम्य सर्वदा अतिसंज्ञकम् अस्ति, अतिसंज्ञकम् अस्ति चेदपि इदानीम् उपपदस्य विषये उपपदं पूर्वं सुबन्तं भवेत् इति अत्र उक्तं खलु। गतिसंज्ञकमपि सुबन्तमेव भवेत्। गतिसमासः इति यत्र वयं वदामः, उपपदसमासस्य विषये इदानीम् उक्तं यत् पूर्वपदम् उपपदसंज्ञकं सुबन्तं भवेत् इति, उत्तरपदं कृदन्तं प्रातिपदिकम् इति। गतिसमासस्य विषये किम् इति चेत् गतिसमासे अपि पूर्वपदं गतिसंज्ञकम् अव्ययं भवति, तत्तु सुबन्तमेव। तर्हि गतिसमासस्य विषये अपि पूर्वपदं सुबन्तं गतिसंज्ञकं भवति, उत्तरपदं कृदन्तं। तर्हि उपपदसमासस्य विषये या चर्चा जाता, अत्र पूर्वपदम् उपपदं सुबन्तम् इति, गतिसमासस्य विषये पूर्वपदं गतिसंज्ञकं सुबन्तं भवेत्, उत्तरपदं कृदन्तम्। अतः सुप् सुपा इत्यस्य सुप् इत्यस्य लुक् कृत्वा अपि पदसंज्ञा तु तिष्ठति एव पूर्वपदस्य। जलेबी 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 तरह आर्ग्युमेण्ट्स् भवति भगिनी, किमर्थम् केवलम् अस्माकं किञ्चित् आस्वादः भवतु इत्यत्र स्थापितम्। To sharpen our buddhi, they say. Exactly. Buddhi jalebi chati jati chati किमपि इच्छति। भगिनी
भगिनि अत्र न तु सुप् इत्यस्य इति अत्र सुप् इत्यस्य निवृत्तिः इति नास्ति इति उक्तं खलु अत्र सुप् इत्यस्य पूर्वपदम् इति अर्थः एव अन्तिमवाक्ये एवं निष्कर्षतः सुपा इत्यस्य निवृत्तिः भवति न तु सुप् इत्यस्य इति उक्तं खलु इत्युक्ते एवं वयम् अवगच्छामः अन्ततो गत्वा सुपा इत्यस्य निवृत्तिः इति एव सर्वत्र भाष्यकारैः उच्यते सुपा इत्यस्य निवृत्तिः परन्तु तर्हि पूर्वपदम् उपपदम् इति अस्ति तर्हि पूर्वपदं तिङन्तं भवितुम् अर्हति वा इति चेत् न भवितुम् अर्हति अतः सुबन्तमेव भवति इति अन्ततो गत्वा निष्कर्षणं यद्यपि सुपा इत्यस्य निवृत्तिः अभवत् तथापि अन्ततो गत्वा उपपदं वस्तुतः कथं वक्तव्यम् इति चेत् उपपदसंज्ञकं समर्थेन कृदन्तेन समस्यते इति वयं वदामः तर्हि उपपदम् इत्यनेन किं भवितुम् अर्हति इति चेत् अत्र सुबन्तमेव भवेत् कृदन्त तिङन्तं न भवेत् कृदन्तमपि न भवेत् कृदन्तं वदति चेत् न लोपः न भवति अस्तु तर्हि अत्र एव स्थगनं कुर्मः चिन्तनं कुर्वन्तु सूत्रं तु उक्तमस्ति यतोहि पर्युदासः अपि च प्रसृज्य प्रतिषेधः द्वयोः उपयोगः अस्ति आमाम् अस्तु अत्र स्थगनं कुर्मः धन्यवादः भगिनी धन्यवादः भगिनी धन्यवादः नमस्कारः धन्यवादः नमस्कारः धन्यवादः